श्री निधये निधये श्री वेंकट कल्याणनिधये श्री निवासाय श्रीनिवासाय लक्ष्मी सविभ्रमालोक सभ्रूविभ्रमचक्षुषे चक्षुषे सर्वलोकानां वेङ्कटेशाय मङ्गलम् श्रीवेङ्कटाद्रिशृङ्गाग्रमङ्गलाभरणाघ्रये मङ्गलानां निवासाय वेङ्कटेशाय मङ्गलम् सर्वावयवसौन्दर्यसम्पदा सर्वचेतसां सदा सम्मोहनायास्तु वेङ्कटेशाय मङ्गलम् नित्याय निरवद्याय सत्यानन्दचिदात्मने सर्वान्तरात्मने श्रीमद् वेङ्कटेशाय मङ्गलम् स्वतः सर्वविदे सर्वशक्तये सर्वशेषिणे सुलभाय सुशीलाय वेङ्कटेशाय मङ्गलम् परस्मै ब्रह्मणे परमात्मने प्रयुञ्जे परतत्वाय वेङ्कटेशाय मङ्गलम् अकालतत्त्वमश्रान्त आत्मानमनुपश्यताम् अतृप्त्यमृतरूपाय वेङ्कटेशाय मङ्गलम् प्रायस्वौ चरणौ पुंसां शरण्यत्वेन पाणिना कृपया दिशते श्रीमद्वेङ्कटेशाय मङ्गलम् दयामृततरङ्गिण्यास्तरङ्गैरिवशीतलैः अपाङ्गैः सिञ्चते विश्वम् य मङ्गळम् स्रग्भूंशाम्बरहेतीनां सुषुमावहमूर्तये सर्वार्तिशमनायस्तु वेङ्कटेशाय मङ्गलम् श्रीमत्सुन्दरजामातृ मुनिमानसवासिने सर्वलोकनिवासाय श्रीनिवासाय मङ्गलम् मङ्गलाशासनपरैर्मदाचार्यपुरोगमैः सर्वैश्च पूवैराचार्यै, सत्कृतायास्तु मङ्गलम् శ్రీ శాసనం సంపూర్ణం ధన్యవాదాలు